श्रीमद्भागवत महापुराण श्रीधरी अथ षष्ठ स्कंध पंचम अध्याय श्री शुक उवाच तस्यां स पांचजन्यां वै विष्णुमायोपबृंहितः हर्यश्वसंज्ञानयुतं पुत्रा न जनयद विभो अपृथक् धर्मशीलास्ते सर्वे दाक्षायणा नृप पित्रा प्रोक्ताः प्रजा सर्गे प्रतीचिं प्रययुर्दिशं तत्र नारायण सरस्तीर्थं सिन्धुसमुद्रयः संगमो यत्र सुमहन् मुनिसिद्ध निसेवितं तदुपस्पर्शनादेव विनिर्धूतमलाशयाः धर्मे पारमहंसे च प्रोत्पन्न मतयोपित तेपीर तप एव उग्रं पित्रा देशे नयन्त्रितः प्रजा विवृद्धये यतान् देवशिष्टान् ददर्श उवाच चाथ हर्यश्वः कथं सक्षथ वै प्रजा अदृष्ट्वान्तं भुवो यूयं बालिशा बत पालकः तथैकपुरुषं राष्ट्रं बिलं चातिष्ठ निर्गमं बहुरूपां स्त्रियं चापि पुमांसं पुंसलीपतिं नदीमुभयतो वाहं पञ्चपञ्चाद्भुतं गृहं क्वचिद्धंसं चित्रकथं क्षौरपव्यं स्वयं भ्रमिं कथं स्वपितुरादेश मविद्वांस विपसितः अनुरूपमभिज्ञाय अहो सर्गं करिष्यथ श्रीशुक उवाच तन्नि सम्याथ हर्यश्वा उत्पत्तिकमनिशया वाचकुटं तु देवर्षे स्वयं विमृशुसुरधिया भूक्षेत्रं जीवसंयम्य न धनादि निधन निजबन्धनम् अदृष्ट्वा तस्य निर्वाणं किमसत् कर्मभिर्भवेत् एकैवेश्वरस्तुर्यो भगवान् स्वाश्रयः परः तम दृष्ट्वा भवं पुंसः किमसत् कर्मभिर्भवेत् पुमान् नैवैति यद्गत्वा बिलस्वर्गं गतो यथा प्रत्यग्रहामाविद इह किमसत् कर्मभिर्भवेत् नानारूपात्मरो बुद्धि स्वैरिणीव गुणान्विता तन्निष्ठामगत सिंह किमसत् कर्मभिर्भवेत् तत्सङ्गंसितैरीश्वर्यं संसरन्तं कुभारयवत् तद्गतिरबुध सिंह किमसत् कर्मभिर्भवेत् सृष्ट्यापेयकरीं मायां बेलाकुलान्तवेगितां मत्स्यतां विज्ञेष किमसत् कर्मभिर्भवेत् पञ्चविंशतितत्त्वानां पुरुषोद्भुतदर्पणम् अध्यात्ममबुध सेह किमसत् कर्मभिर्भवेत् ऐश्वरं शास्त्रमुत्सृज्य बन्धमोक्षानुदर्शनं विविक्तपदमज्ञाय किमसत् कर्मभिर्भवेत् कालचक्रं भ्रमिस्तीक्ष्णं सर्वं निष्कर्षय जगत् स्वतन्त्रमबुध सेह किमसत् कर्मभिर्भवेत् शास्त्रस्य पितुरादेशं यो न वेद निवर्तकं कथं तदनुरूपाय गुणविश्रम्भ्युपक्रमेत् इति व्यवसिता राजन् हर्यश्वः एकचेतसः प्रययुस्तं परिक्रम्य पन्थान मनिवर्तनम् स्वरब्रह्मणि निर्वात ऋषिकेशपदाम्बुजे अखण्डं चित्तमावेश्य लोकाननुचरन्मुनिः नाशं निशम्य पुत्राणां नारदाशीलशालिनाम् अन्नतप्यतः कः शोचन सुप्रजास्त्वं सुचाम्पदं सभूय पाञ्चजन्याया मजेन परिशान्तितः पुत्रा न जनय दक्षः सबलान् स्वान् सहस्रशः तेऽपि पित्रा समाधिष्ठा प्रजा सर्गे धृतव्रताः नारायण सरोजगुर्यत्र सिद्धा स्वपूर्वजाः तदुपस्पर्शनादेव विनिर्धूतमलाशयाः जपन्तो ब्रह्मपरमं ते पुष्टेऽत्र महत्तपः अभक्ष्या कतिचिन्मासन् कतिचित् वायुभोजनाः आराधयन् मन्त्रमिम मव्यस्यन्त ईडस्पतिम् ॐ नमो नारायणाय पुरुषाय महात्मने विशुद्धशतधीष्ण्याय महाहंसाय धीमहि इति तानपि राजेन्द्र प्रतिसर्ग धियो मुनि उपेत्य नारद प्राह वाचः कूटानि पूर्ववत् दाक्षायणः संशृणुत गदतो निगमं मम अन्विच्छता अनुपदवीं भ्रातॄणां भ्रातृवत्सलः भ्रातॄणां प्रायणं भ्राता यो अनुतिष्ठति धर्मविद स पुण्यबन्धुः पुरुषो मरुद्भिः मोदते एतावदुक्ता प्रयो नारदो मोघदर्शनः तेऽपि चानुगमनमार्गं भ्रातॄणामेव मारिष सदृचीनं प्रतिचीनं परस्यानुपथं गतः नाद्यापि ते निवर्तन्ते पश्चिमा यामिनीरिव एतस्मिन् काले उत्पातन्
बहुन पश्यन् प्रजापतिः पुरवन्नारद कृतं पुत्रनाशमुपाश्रणोद चुक्रोध नारदायासौ पुत्रशोक विमर्शितः देवर्षिमुपलभ्यः रोषाद् विस्फुरितादरः दक्षोवाच अहो असाधो साधूनां साधुलिङ्गे नष्टया असाधु कार्यभकाणां भिक्षोर्मार्गः प्रदर्शितः ऋणस्त्रीभिरमुक्ताना ममीमां शितकर्मणां विघातः श्रेयसः पाप लोकयोरुभयोः कृतः एवं त्वं निरनुक्रोशो बालानमतिभिधरेः पार्षद मध्ये चरसि यशवः निरपद्रवः ननु भागवता नित्यं भूतानुग्रहकातरः इति त्वां सौहृदग्नं वै वैरं करम वैरिणाम्। नेथं पुंसां विराहस्या त्वया केवलिनामृषा मनसि यद्युपशमं स्नेहपाशनिकृन्दनं नानुभूय न जानाति पुमान् विषय तीक्ष्णतां निर्विद्येत स्वयं तस्मान् न तथा भिन्नदेहि परहे यन्नस्तुं कर्म सन्धानं साधूनां गृहमेधिनां कृतवान् सिदुर्मर्षं विप्रियं तमर्षितं तन्तु कृन्दन यन्नस्त्व मभद्रमतरः पुनः तस्मान् लोकेषु ते मूढ नवभेद न भवेद् भ्रमतः परं श्रीशुकोवाच प्रतिजग्राह तद्वाढं नारदः साधुसम्मतः एतावान् साधुवादो हि तितिक्षेते स्वरः स्वयम् इति श्रीमदात्मा प्राणे षष्ठकन्दे नारदशापुनां पञ्चमध्याय श्रीहरये नमः। श्रीकृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव जिह्वे पिबसा मृतमेत देव गोविंद दामोदर माधवेति।